श्रीगुरुभ्यो नमः श्रीवादिराजतीर्थकृतश्रीनरहरि अष्टकम् यद्धितं तव भक्तानाम् अस्माकं रुहरे हरे तदा शुकार्यं कार्यज्ञ प्रलयार्कायुतप्रभा रटत्सटोग्रभ्रुकुटी कठोरकुटिलेक्षणा नृपञ्चस्य ज्वला उज्ज्वला स्यारिन् हरे हर उन्नद्धकर्णविन्यास विवृताननभीषण गतभूषणमे शत्रुन् हरे नर हरे हर हरेशिखिशिखोद्भास्व दुरक्रूरनखोत्कर संहर दंष्ट्रो उग्रस्फुर जिह्वानृसिंह मे जठरस्त जगज्जाल करकोट्युद्यतायुधा कटिकल्पतटित्कल्प वसनारिन् हरे हर रक्षोद्यक्ष बृहद्वक्षो नरहर्यक्षमे शत्रु पक्षकक्षं हरे दहा विधिमारुतशर्वेन्द्र पूर्वगीर्वाणपुङ्गवैः सदानताङ्घ्रिद्वन्द्वारिन् नरसिंहाहरे हर भयङ्करोर्वलङ्कार वरहुङ्कारगर्जित हरे नर हरे शत्रून् मम संहर संहर वादिराजयति प्रोक्तं नरहर्याष्टकं नवं पठन् कृपया रिपुन् संहरति क्षणात् इति श्रीमद्वादिराजपूज्यचरणविरचितं श्रीनरहर्याष्टकं सम्पूर्णम्